शरीरस्य च वैद्यकेन योऽपाकरोत् तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। पृथ्वीराज महोदय अस्ति वा? गुणपर्वाणि तस्य इदानीं चित्रं भवान् पश्यति। अत्र विशेषः ये वर्तुलात् बहिः सन्ति तत्र तु विशेषाः ते सन्ति 16। आकाशः वायु अग्नि आप पृथ्वी कर्मेन्द्रियाणि ज्ञानेन्द्रियाणि मनः। अविशेषः 6 शब्दः स्पर्श रूपं रस गंध अहंकार। लिंगमात्रं महत् अविशेषः प्रकृति। एवं एतत् सर्वं विशेष अविशेष लिंगमात्रम् अलिंगम गुणानां पर्वाणि एतानि सन्ति। एवं गुणपर्वाणि सन्ति। अन्यत ह्यः भगिनी डॉक्टर तुलसी भगिनी पृष्ठवती आसीत् चित्तस्य स्वरूपं किं कीदृशम् अस्ति। चित्तविषये अस्माभिः किं कथं तस्य ज्ञानं करणीयमस्ति। चित्तं किम् इति प्रश्नः आसीत् भगिनी। तुलसी भगिनी अस्ति? डॉक्टर तुलसी इदानीं न स्यात्। अष्टांग योग विषये वयं ह्यः आरब्धवन्तः। आगच्छति समीचीनं। यदा आगच्छति तदा पश्यामि। विभूतिपादः विभूतिपादस्य ह्यः आसीत् आरम्भः। तत्र देशबन्धश्चित्तस्य धारणा ध्यानं समाधि एकत्र यदा त्रयं भवति तर्हि तस्य नाम संयमः। संयमस्य जयात् प्रज्ञायाः आलोकः भवति। तस्य योगस्य भूमिषु विनियोगः करणीयः भवति। एवं प्रज्ञालोकस्य एतत् त्रयं तु पूर्वेभ्यः अन्तरङ्गम् अस्ति। तदपि निर्वीज समाधे बहिरङ्गम्। अनन्तरम् आसीत् यदा अत्र सांख्यशास्त्रे योगशास्त्रे प्रकृति अस्ति। तत्र त्रयः गुणाः सन्ति। तेषाम् एव अग्रे अग्रे तेषां परिणामः भवति। परिणामः नाम परिवर्तनं तत्र भवति। मूल प्रकृति अस्ति तत्र महत्रूपेण महतः अहङ्कारः अहङ्कारात् तत्र अन्ये तस्य विकाराः। यदा स्थूल महाभूतानि भवन्ति तदा तेषाम् अपि परिणामः भवति। परन्तु तत्र भिन्नरूपेण तत्र द्रष्टुं शक्नुमः वयं। स्थूल महाभूतानां परिणामः तु धर्मलक्षण अवस्था परिणामः। धर्म परिणामः यदा एकः धर्मः तत्र दृष्टिगतः भवति उदितः भवति। यथा सुवर्णः अस्ति यस्मिन् समये तत्र कुण्डल धर्मः अस्ति तदा तु कुण्डल धर्मे अस्ति यथा तस्य रूपम् अस्ति। पूर्वमत्र पिंड रूपेण अस्ति अनन्तरं शलाका रूपेण अस्ति कुण्डल रूपेण अस्ति इति धर्म परिणामः तस्य परिवर्तनं भवति। लक्षण परिणामः धर्मी तो तथैव तिष्ठति। तस्य इदानीं कुण्डल रूपेण अस्ति तस्य अर्थः अस्ति पूर्वलक्षणं तस्य न दृश्यते। एवं तथा
अवस्था परिणामः क्रमशः तत्र परिवर्तनं भवति। एकस्मिन् क्षणे एव परिवर्तनं न भवति वस्तुषु। यथा घटः अस्ति, सः क्रमशः पुरातनः भवति। अस्माकं शरीरम् अस्ति, पूर्वं नूतनं भवति, क्रमशः वृद्धावस्थायां गच्छति। परन्तु अस्मिन् क्षणे कियत् पुरातनं जातं शरीरम् इति तु तत्र मापनं नास्ति, परन्तु तस्य परिणामनं जायमानम् अस्ति। तादृश अवस्था परिणामः एतेषु भवति। चित्तस्य कीदृशः परिणामः भवन्ति? तत्र तु चित्तस्य परिणामः उक्ताः सन्ति। तत्र त्रिविधः परिणामः। निरोध परिणामः अस्ति। यदा तत्र निरोध संस्काराणाम् उदयः भवति, व्युत्थान संस्काराणाम् आविर्भावः भवति, व्युत्थान संस्काराः न्यूना न्यूना जायमाना भवन्ति, निरोध संस्काराः प्रबलाः जायमाना भवन्ति, सः तु चित्तस्य निरोध परिणामः अस्ति। निरोध संस्काराणाम् उदयः भवति तादृश, तदा निरुद्धं चित्तम्। अनन्तरं द्वितीयम् अस्ति समाधि परिणामः। निरुद्ध चित्तस्य स्थिति भवति, तत्र सर्वार्थता आगच्छति, सर्वेषु विषयेषु वश्यता भवितुं शक्नोति। तत्र सर्वार्थतातः एकाग्रतां प्रति गमनम् एषः समाधि परिणामः अस्ति। निरुद्धं चित्तं, तत्र इन्द्रियाणि बाह्यवृत्तयः निरुद्धाः तावदेव। ततः समाधि यदा भवति तर्हि एकाग्रतां प्रति चित्तं गच्छति। एकाग्रता संस्काराः तस्य उदिताः भवन्ति, तेषां प्राबल्यं भवति। सर्वार्थता संस्काराः न्यूना भवन्ति। अनन्तरम् एकाग्रता परिणामः अस्ति। यदा एकाग्रं चित्तम् अस्ति तत्तु तुल्य प्रत्ययाः भवन्ति, शान्तोदिताः भवन्ति। शान्ता जायमाना सन्ति, उदीयमाना सन्ति, परन्तु समानाः प्रत्ययाः सन्ति। तेषामेव पुनः पुण्येन उदय भवति, द्वितीयस्य उदय, तृतीयस्य उदय, चतुर्थस्य उदय। कश्चित् स्तरः तु तेषाम् अस्ति। एषः चित्तस्य एकाग्रताः परिणामः अस्ति। त्रिविध परिणामः चित्तस्य उक्ताः सन्ति। त्रिविध एव परिणामाः अन्य तत्र भूतानाम् उक्ताः सन्ति। एवं चित्तस्य भूतेषु अपि तत्र शांत उदित व्यपदेश्य धर्मानुपाति धर्मी। धर्मी तु तत्रैव भवति, सः धर्मी अस्ति, तस्मिन् परिवर्तनं न भवति। तस्य धर्माणां दर्शनं भवति। शान्ता धर्माः सन्ति, ये तु भूतकालिक धर्माः। उदिताः वर्तमानकालिक धर्माः। अव्यपदेश्य धर्माः इदानीं न प्रत्यक्षा जाता, न प्रकटिता, तादृश अव्यपदेश्य धर्मः। यथा सुवर्णः अस्ति, तस्य शान्त धर्मः, तस्य पिंड रूप धर्म शान्ता, इदानीं पिंड रूपेण नास्ति। शलाकार रूपेण तस्य यः धर्मः अस्ति सः उदितः, इदानीं शलाकार रूपेण दृश्यते। अव्यपदेश्य धर्मः अस्ति, अनन्तरकाले कुंडल रूपं तस्य आगमिष्यति, सः तु अव्यपदेश्य धर्मः अस्ति। परन्तु सुवर्णः तत्रैव तिष्ठति, तस्मिन् परिवर्तनं नास्ति, तस्य स्वरूपे एव परिवर्तनम् अस्ति, तस्य धर्म परिवर्तनं तावत्। क्रमान्यत्वं परिणामान्यत्वे हेतु। यदि भिन्न क्रमेण वयं कुर्मः तर्हि तेन भिन्न परिणामः अन्य परिणामः आगच्छति इति वदति। किमर्थम् एतत् सर्वं परिणामत्रयम् उक्तं? विभूति नाम चर्चा इदानीं प्रचलति, तदा विभूतीनां विषये वदति। यदा त्रिषु परिणामेषु संयमं कुर्मः तदा अतीत अनागत ज्ञानं भवति। यदा भूतेषु संयमं कुर्मः तदा भूतस्य नाम महाभूतेषु कुर्मः तर्हि तस्य स्वरूपस्य अतीत रूपं किम् आसीत्, वर्तमान किम् अस्ति, अनागतं किम् अस्ति, एतादृशं वृक्षे संयमं कुर्मः तदा तस्य
अतीत रूपम किम आसीत् बीज रूपेण आसीत् लघु पादप रूपेण आसीत् वर्तमान समय तस्य यादृशं रूपम् अस्ति तत् दृश्यते अनागतम् अस्ति तस्य काष्ठेन वयं किमपि आसन्दम् इत्यादिकं कर्तुं शक्नुमः तादृशं तस्य ज्ञानं भवति इन्द्रियाणामपि तादृशम् एव भवति अस्माकम् अपि तादृशं भवति इति महाभूतानां सामान्येन उदाहरणम् एकं दत्तम् अनन्तरं सर्वभूतऋतज्ञानं सर्वप्राणिजातस्य शब्दानां तेषां ज्ञानं भवति ते किं वदन्ति किं वक्तुम् इच्छन्ति कस्मात् भवति शब्द अर्थ प्रत्ययानां तत्र संयमात् यदा शब्दे अर्थे तस्य प्रत्ययनं ज्ञाने तत्र इतर इतर अध्यासः अस्ति अन्येषां परस्परं संकीर्णाः सन्ति ते यदा एतेषां पृथक् विभागेषु संयमं कुर्मः प्रकृति प्रत्यया एवं तस्य पृथक् पृथक् वयं संयमं कुर्मः तदा सर्वभूतऋतज्ञानं भवति संस्कार साक्षात्करणात् पूर्वजाति ज्ञानं यदा संस्काराणां साक्षात्कारं कुर्मः तदा पूर्वजाति ज्ञानं भवति यत्किमपि कर्म कश्चित् करोति तस्य संस्काराः चित्ते चेतसि स्मृतिरूपेण तिष्ठन्ति यदा तेषु संयमं कुर्मः तेषां साक्षात्कारं कुर्मः तर्हि कः संस्कारः कदा अत्र प्रविष्टः अस्ति अस्मिन् समये तदा पूर्वजाति ज्ञानं भवति यथा वयं सीसीटीवी द्वारा पश्यामः कस्य अत्र कदा आगमनम् आसीत् तदा समयं सूच्यते अस्मिन् समये एतत् चित्रम् अत्र संगृहीतम् अस्ति तथैव अस्माकम् अपि चित्तमध्ये संस्काराः कर्मणां कारणतः भवन्ति किं कर्म कस्मिन् काले कृतवन्तः यदा संस्काराणां साक्षात्कारः भवति तदा पूर्वजाति ज्ञानं भवति इति वदति सूत्रकारः प्रत्ययस्य परचित्त ज्ञानं यदा अन्यस्य चित्तस्य प्रत्यय विषये वयं संयमं कुर्मः तस्य चित्ते इदानीं किं ज्ञानम् अस्ति तदा तस्य चित्तस्य ज्ञानं भवति परन्तु इति वदति न च तत्सालम्बनं तस्य चित्तं कीदृशम् अस्ति तस्य तु आलम्बनं न भवति तस्मात् तद्विषये वयं वक्तुं न शक्नुमः अनन्तरम् अन्तर्धानम् इति एकः कश्चित् विषयः आगतः कायरूपसंयमात् तत् ग्राह्य आगतं ग्राह्यशक्ति स्तम्भे चक्षु प्रकाशः संप्रयोगे अन्तर्धानम् अस्माकं कायः अस्ति तस्य तु काचित् ग्राह्यशक्ति अस्ति यस्मात् अन्य तत्र अस्माकं रूपस्य ग्रहणं करोति तदा योगी यदा तत्र तस्मिन् रूपे संयमं करोति तदा ग्राह्यशक्तेः स्तम्भनं करोति ग्राह्यशक्तेः स्तम्भनं करोति तर्हि अन्यस्य चक्षुप्रकाशस्य असंप्रयोगः तत्र भवति तस्य चक्षुषः प्रकाशः तत्र संपृक्तः न भवति संबद्धः न भवति तेन अन्तर्धानं भवति योगिनः कश्चिदपि द्रष्टुं न शक्नोति इति अन्तर्धानं कर्म सोपक्रमम् अस्ति निरूपक्रमम् अस्ति यस्य इदानीं फलस्य आरम्भः जातः अस्ति उपक्रमकर्म अस्ति निरूपक्रमः अस्ति यस्य फलस्य आरम्भः न जातः इदानीं पर्यन्तं परन्तु तत् फलं भोक्तव्यम् अस्ति अस्मिन् जन्मनि तादृशं कर्म अस्ति यदि द्वयोः मध्ये संयमं करोति योगी तर्हि अपरान्तज्ञानं भवति कदा पर्यन्तम् एतेषां फलानि भुक्तानि भवन्ति तावत् पर्यन्तम् अस्मिन् जन्मनि अस्माकं शरीरे अस्माभिः स्थातव्यं तो एवं सः तत् ज्ञातुं शक्नोति
अथवा अरिष्टेभ्यः अपि भवति अपरान्त ज्ञानम्। अरिष्टानि भिन्न भिन्न शास्त्रेषु वैदिक शास्त्रेषु अन्यत्रापि उक्तानि सन्ति। मैत्र्यादिषु बलानि, यदा मैत्र्यादिषु वयं संयमं कुर्मः तर्हि तादृशं बलं लभ्यते। मैत्री करुणा मुदिता उपेक्षा इत्यादिकं तादृशं बलं भवति। बलेषु हस्तिबलादीनि, यदा बले वयं संयमं कुर्मः तर्हि हस्तिसदृशं बलम् अस्ति, सिंहसदृशं बलम् अस्ति, तादृशेषु वयं योगिनः तत्र तादृशं बलं प्राप्नुवन्ति। प्रवृत्त्यालोकन्यासात् सूक्ष्मं व्यवहित विप्रकृष्ट ज्ञानं, यदा प्रवृत्ति भवति, ज्योतिष्मती प्रवृत्ति उत्पन्ना भवति, तदा तस्य आलोकन्यासेन प्रवृत्ति ज्योतिष्मती भवति, तत्र प्रकाशयुक्ता भवति, तर्हि तस्य आलोकस्य न्यासेन सूक्ष्म व्यवहित विप्रकृष्टानां च ज्ञानं भवति। यत्किमपि वस्तु अतीव सूक्ष्मम् अस्ति, व्यवहितम् अस्ति, दूरम् अस्ति, तस्यापि ज्ञानं भवति। भुवन ज्ञानं सूर्ये संयमात्, यदा सूर्ये संयमं कुर्मः तदा भुवनस्य विषये ज्ञानं भवति। चन्द्रे संयमं कुर्मः तर्हि ताराव्यूह ज्ञानं भवति इत्यादिकम्। ध्रुवे तद्गति ज्ञानं, ताराव्यूह नाम गति विषये ज्ञानं भवति यदा ध्रुवे वयं संयमं कुर्मः। नाभिचक्रे संयमं कुर्मः तर्हि कायव्यूह ज्ञानं भवति। अस्माकं शरीरस्य स्थिति, कथं शरीरस्य सर्वाणि अंगानि कार्यं कुर्वन्ति तद्विषयकं ज्ञानं भवति। कंठकूपे क्षुत्पिपासा निवृत्ति, यदा कंठकूपे संयमं करोति तर्हि क्षुधा पिपासा च निवृत्ताः भवन्ति, क्षुत्पिपासा निवृत्ति भवति कंठकूपे संयमात्। कूर्मनाड्यां यदा संयमं करोति तदा स्थैर्यं भवति। कंठकूपस्य किंचित् अधोभागे वक्षसि एषा कूर्मनाडी अस्ति इति योगस्य अन्यन्य आचार्याः वदन्ति। एड्मिट् करोतु अशोक। मूर्धज्योतिषी सिद्ध दर्शनम, यदा मूर्धज्योतिषी संयमं कुर्मः तर्हि सिद्धानां दर्शनं कुर्मः। अन्यत् उक्तं प्रातिभात् वा सर्वं, यदा प्रातिभ ज्ञानं भवति तदा एतत् सर्वमपि सिद्धं भवति। नाम यावत्याः सिद्धयः उक्ताः सन्ति ताः सर्वाः प्रातिभ ज्ञानेन अपि भवन्ति। हृदये चित्त संवित्, यदा हृदये वयं संयमं कुर्मः तर्हि चित्त विषयक स्वरूपस्य ज्ञानं भवति। चित्तस्य ज्ञानं भवति। सत्वपुरुषयोरन्यता संकीर्णयोः प्रत्यया विशेषो भोगः, परार्थात् स्वार्थ संयमात् पुरुष ज्ञानम्। सत्वस्य पुरुषस्य च अत्यंत असंकीर्णयोः, एतयोः संकीर्णता तो वस्तुतः नास्ति, परन्तु एतयोः संकीर्णतायाः प्रत्ययः विशेषः भवति। अस्माकं प्रतीति भवति सत्वस्य पुरुषस्य च। तत्र एषः प्रत्ययः किमर्थम् अस्ति? भोगः, विशेष प्रत्ययः अस्ति, अस्माकं प्रतीति अस्ति, तस्य नाम एव भोगः अस्ति। परन्तु सत्वस्य एषा स्थितिः अस्ति परार्थात् अन्यस्य कृते अस्ति। सत्वस्य दृश्यं यत् अस्ति तत्तु अन्यस्य कृते, स्वस्य कृते नास्ति, यतोहि तत्तु जड अस्ति। तस्मात् भवति स्वार्थ संयमात् पुरुष ज्ञानम्। यदा वयं स्वार्थे संयमं कुर्मः, नाम पुरुषः आत्मनि संयमं करोति, तदा पुरुष ज्ञानं भवति, तस्य स्पष्टता भवति।
यदा पुरुष ज्ञानं भवति ततः प्रातिभ श्रावण वेदना दर्शा स्वाद वार्ता जायन्ते। एतत् प्रातिभ ज्ञानं पूर्वं त्रयस्त्रिंशे सूत्रे उक्तं। यत्र स्लाइड् मध्ये प्रथमं प्रातिभाद् वा सर्वं। प्रातिभ ज्ञानस्य कदा उत्पत्ति भवति, कदा उदय भवति, यदा पुरुषः आत्मनि संयमं करोति तदा पुरुष ज्ञानं भवति। पुरुष ज्ञानेन प्रातिभ ज्ञानम् उदेति। प्रातिभ ज्ञानेन प्रातिभ श्रावण वेदना आदर्श स्वाद वार्ता जायन्ते। दिव्य गंध रूप रस स्पर्श इत्यादीनाम् आस्वादः भवति। एतत् सर्वं तु समाधौ उपसर्गाः ते। एते सर्वे विषयाः ये उक्ताः सन्ति, सर्वाः सिद्धयः सन्ति। एते तु समाधौ उपसर्गाः, विघ्नरूपाः सन्ति, बाधारूपाः सन्ति सिद्धयः। व्युत्थाने तु एतेषां नाम सिद्धिः अस्ति। यदा लोके भवति तर्हि लोकानां दृष्टौ जनानां दृष्टौ यदा वित्थानकालः अस्ति, भोगानां भोगकालः अस्ति, तदा तु एतः सिद्धयः सन्ति। समाधिनिमित्तम् उपसर्गाः विघ्नाः। हाँ, अन्यत् उक्तं चित्तस्य परशरीरावेशः। चित्तस्य परशरीरावेशः, चित्तस्य अन्यस्मिन् शरीरे आवेशः भवति तदा बन्धकारण शैथिल्यात्। यदा बन्धस्य कारणस्य शैथिल्यं भवति, नव बन्धमस्ति अस्माकं संयोगः, शरीरेण सह संयोगः, स तु बन्धः। कस्मात् अविद्यादि क्लेशेभ्यः स संयोगः भवति। तस्य यदि शैथिल्यं भवति तथा च प्रचार संवेदनात् अपि भवति, तदा वदति एषः परशरीरावेशः भवति। अन्यस्य शरीरे अपि तदा प्रवेशः, परकाया प्रवेशः या सिद्धिः उक्ता अस्ति, तादृशी सिद्धिः भवति। उदान जयात् जलपंक कंटकादिषु असंगः उत्क्रांतिश्च। अस्माकं पंच प्राणाः भवन्ति। प्राण अपान समान उदान व्यानम्। एवं तत्र प्राणानां कार्यमपि निश्चितमस्ति। पंच प्राणानां तेषां स्थानमपि शरीरे निश्चितमस्ति। प्राणस्य स्थानं नासिकाग्रभागतः हृदयदेशपर्यन्तम्, अपानस्य नाभिदेशतः पादतलं यावत् तत्र मूत्रपुरीश त्याग इत्यादिकं सर्वम् अपानस्य कारणतः भवति। समानं हृदयप्रदेशात् नाभिप्रदेशपर्यन्तम् एतस्य स्थानमस्ति। समान प्राणस्य संपूर्णे शरीरे रसानां प्रापणम् एतस्यैव कार्यमस्ति समान प्राणस्य। उदानं कंठप्रदेशात् शिरोप्रदेशपर्यन्तं, शिरोभागपर्यन्तम् एतस्य कार्यमस्ति। यदा एतस्य ऊर्ध्वगतिः अस्ति, उपरि गतिं करोति, प्रयाणकाले तेन एव एष्टे उदान प्राणाः एव अस्माकं शरीरस्य सम्बन्धं व्यष्टि प्राणेन सह कारयति। सूक्ष्म शरीरेण सह बहिः यत् वयं गच्छामः तत्तु उदान प्राणस्य कारणतः, उदान प्राणेन सह। व्यानं संपूर्णे शरीरे व्यापकः अस्ति, तस्मात् व्यानम् अस्ति। अत्र वदति उदान जयात् जलपंक कंटकादिषु असंगः। यदा उदान प्राणस्य जय भवति, ऊर्ध्वगतिः तस्य अस्ति, तत्र यदा जयं प्राप्नुमः, तत्र अधिकारं कुर्मः, तदा
जल कंटक इत्यादिषु असंगः भवति, एतत् सर्वम् अस्माकं कृते बाधां न जनयन्ति, उत्क्रान्ति भवति, उपरि गन्तुं तत्र सामर्थ्यं भवति। अग्रे अपि उक्तमस्ति समानजयात् ज्वलनम्। यदा समान प्राणस्य जय भवति, समान प्राणस्य कार्यं रसानां संपूर्ण शरीरे प्रापणम्। यदा तत्र जय भवति तर्हि सर्वत्र अस्माकं समानरूपेण उचित प्रमाणेन रसानां प्राप्ति भवति, कुत्रचित् अपि रोगः न तिष्ठति। तेन ज्वलनं, ज्वलनं नाम यथा अग्निज्वलनम् अस्ति तथा नास्ति, प्रकाशितं भवति अस्माकं शरीरं, तस्य अर्थः सः अस्ति ज्वलनं, समानजयात् ज्वलनम्। एवं श्रोत्राकाशयोः संबंध संयमात् दिव्यं श्रोत्रं। यदा श्रोत्रस्य आकाशयोः च संयमं कुर्मः, संबंधे संयमं कुर्मः, तर्हि दिव्य श्रोत्रं भवति। कायाकाशयोः संबंध संयमात् लघु तुल समापत्तेश्च आकाशगमनम्। लघुत्वं भवति, तथा च आकाशगमनम्, आकाशगमनस्य तत्र कारणम्। अत्र बहिराकल्पिता वृत्तिर्महाविदेहा। यदा समाधिं कुर्मः, संयमं कुर्मः, तदा मनसः शरीरात् बहिर्देशे वयं संयमं कुर्मः। संयमं कुर्मः तदा तु वृत्तिमात्रेण अस्ति, केवलं काल्पनिक रूपेण अस्ति, सा तु बहिः कल्पिता वृत्तिः अस्ति, तस्य नाम विदेहा वृत्ति। यदा एषा वृत्ति कल्पिता नास्ति, स्वाभाविकी अस्ति, मनसः बहिर्देशे संयमः स्वयमेव संकल्पमात्रेण एव शक्यं यदा भवति, तदा एषा बहिराकल्पिता वृत्तिः भवति, एषा महाविदेहा। महाविदेहा वृत्तिः यदा भवति तदा प्रकाशावरणक्षयः भवति, प्रकाश आवरणस्य क्षयः भवति। अत्र भूतजय इन्द्रियजय। महाभूता नाम पंचविध एवं स्वरूपमस्ति, तस्य वयं पंच क्रमा नाम रूपं वदामः, वक्तुं शक्नुमः। यथा स्थूल रूपमस्ति, स्थूलभूतं, पृथ्वी भूतानाम् आकाराः अस्ति, स्थूल आकारः अस्ति, जलमस्ति, यद् दृश्यते स्थूलं। स्वरूपं तस्य नियत धर्मः अस्ति, येन एतेषां विशेष ज्ञानं भवति। यथा जलस्य धर्मः स्नेहः अस्ति, पृथ्व्याः धर्मः गन्धः अस्ति, तादृश वायोः स्पर्शः अस्ति, एतत् एतस्य स्वरूपम् अस्ति। स्थूलं यद् दृश्यते स्वरूपम् अस्ति, स्वरूपतः सा स्थितिः अस्ति भूतानाम्। अनन्तरं सूक्ष्म स्थितिः एतेषां, सूक्ष्म रूपम् अस्ति तन्मात्राणि, रूप रस गंध स्पर्श इत्यादि तन्मात्राणि सन्ति महाभूतानां, तदेव कारणमस्ति स्थूल सूक्ष्मम्। अनन्तरम् एतेषाम् अन्वयः अस्ति। कथं स्थूल तन्मात्राणि कथम् उत्पन्नानि सन्ति, तदा गुणेभ्यः, त्रयः गुणाः एतेषाम् अन्वयः अस्ति। तथा च एतेषां प्रयोजनं किम् अस्ति, भोगापवर्गः। एवं पंचविध अर्थत्वात् अर्थेषु यदा संयमं कुर्मः तदा भूतजयः भवति। महाभूतानां स्थूल रूपम् अस्ति,
दृश्यते यत् स्वरूपम् अस्ति तस्य विशिष्ट जलस्य यत् विशेष धर्मः अस्ति तादृशं स्वरूप तस्य धर्मः विशेष धर्म विशेष सूक्ष्मं तस्य तन्मात्राणि अन्वयः त्रयः गुणः तस्य तेभ्य एव उत्पत्ति जाता अस्ति तस्य प्रयोजनं किमस्ति भोगः अपवर्गः च यदा एतेषु संयमं कुर्मः पंचसु अपि तदा भूतजय भवति भूतविषये महाभूतानां विषये सर्वं योगी ज्ञातुं शक्नोति तेन अणिमादि सिद्धीनां प्रादुर्भावः भवति एकं भूतजयेन अणिमादि प्रादुर्भावः भवति काय संपत् भवति तथा च तद्धर्मान् अभिघातश्च तद्धर्माणां नाम महाभूतानां धर्मात् अनभिघातः भवति महाभूतानां धर्माणि न पीडयन्ति अस्मान् धर्माणि नाम यथा पृथ्वी अस्ति कठोरता अस्ति तर्हि सा कठोरता न पीडयति अस्मात् अस्मान् न बाधां न जनयति वयं बाधारहित्या अन्यत्र गन्तुं शक्नुमः तथैव जलमस्ति तत्र अस्माकं निमज्जनं न भवति वयं सुखेन तस्य उपरि अपि गन्तुं शक्नुमः एतादृशम् अस्ति तद्धर्मान् धर्मात् अनभिघातः काय सम्पत् अग्रे सूत्रे वदति अणिमादि प्रादुर्भावः अणिमादि सिद्ध सूक्ष्मत्वं भवति लघिमा लघुत्वं भवति हल्कापनं भवति स्थूलसदृशं भवति तथा आकाशगमनम् इत्यादिकं कर्तुं शक्नोति महिमा अस्ति विशालः विशालता वैशाल्यं विस्तारः इत्यादिकं पर्वताकारः भवितुं शक्नोति इत्यादिकं प्राप्ति यदि इच्छति तत् प्राप्तुं शक्नोति प्राकाम्यम् इच्छापूर्त्यां बाधा न भवति वशित्वं महाभूतानि वशे भवन्ति यथा वयम् इच्छामः तथा तेषां चालनं कर्तुं शक्नुमः ईशित्वं वस्तूनाम् उत्पादन विनाश सामर्थ्यं भवति ईशित्वं भवति तथा च यत्र कामवसायित्वं यत्र कामावसायित्वम् अस्ति कामनापूर्ति भवति संकल्पपूर्ति च भवति यादृशः संकल्पः भवति तादृशः संकल्पः शीघ्रमपि पूर्णः भवति यत्किमपि कामयते तस्य पूर्तिर्भवति एतत् अष्टसिद्धयः उक्ताः सन्ति अणिमादि एतेषां प्रादुर्भावः भवति भूतजयात् अथ च कायसम्पत् भवति किम् अस्ति कायसम्पत् रूपम् अस्ति लावण्यम् अस्ति बलम् अस्ति वज्रसंहननत्वानि कायसम्पत् एवं रूपं सुन्दरः दृश्यते कश्चित् तादृशं रूपम् अस्ति यथा मुखाकृति इत्यादिकम् अस्ति तथा सुन्दरं दृश्यते लावण्यं सर्वेषु अंगेषु सौन्दर्यं लावण्यं भवति तत् लावण्यं बलं बलस्य प्राप्तिः भवति वज्रसदृशी कठोरता अपि भवति अंगेषु केवलं लावण्यमात्रेण सुकोमलता इति न भवति लावण्यम् अपि भवति तथा च शरीरस्य सर्वाणि अंगानि कठोराणि अपि भवन्ति तादृशम् अस्ति एतस्य नाम कायसम्पत् भूतजयेन कायसम्पत् भवति अणिमादि सिद्धि भवति तथा च भूतानां कारणतः बाधा न भवति एवं त्रिविधम् उक्तम् यथा पूर्वं भूतजयः भवति तत्र तु पंचसु यदा संयमं कुर्मः तदा भूतजय भवति तथैव इन्द्रियजय अपि उक्ता इन्द्रियजय अपि कथम् उक्तमस्ति यदा तस्य ग्रहण स्वरूपम् अस्मिता अन्वय अर्थवत्वम् इन्द्रियाणां पंचसु अवस्थासु संयमं कुर्मः तदा इन्द्रियजय भवति ग्रहण रूपम् इन्द्रियाणां यथा इन्द्रिय गोलकम् अस्ति ग्रहण समये यादृशी वृत्ति भवति इन्द्रियस्य नेत्रेन्द्रियस्य वृत्ति रूपग्रहणं तादृशं ग्रहणम् इन्द्रियाणां बाह्य रूपम् अस्ति तस्य स्वरूपमपि तादृशम् उक्तम् एषा तु इन्द्रियाणां स्वरूपावस्था अस्ति
इन्द्रियाणां प्रकाशकत्वं यथा नेत्रेन्द्रियस्य कार्यं प्रकाशकत्वं प्रकाशकत्वं स्वरूपं तादृशं स्वरूपम् अस्ति स्वरूपावस्था अस्मितावस्था इन्द्रियाणाम् उक्ता सा तु कारणमस्ति इन्द्रियाणां कारणमस्ति तत् अस्मिता अहङ्कार कारणता भवति यदा तस्य विषये तस्य अवस्थायाः अपि ज्ञानं भवति पुनः अन्वयं सत्रजस्तमः तयो गुणाः तेषामेव कारणतः इन्द्रियाणि सन्ति एवं यदा अर्थवत्वं पुरुषस्य भोगापवर्गः तर्हि इन्द्रियाणामपि पंचसु अवस्थासु यदा संयमं कुर्मः तदा इन्द्रियजय भवति पूर्वं पंचसु अवस्थासु संयम कुर्मः भूतानां तदा भूतजय उक्तम् इन्द्रियजय कारणता उक्तं मनोजवितं भवति विकरण भावः भवति प्रधान जयः भवति त्रिविधानि फलानि इन्द्रियजयस्य उक्तानि सन्ति मनोजवित्वम् अस्माकं शास्त्रेषु त्रयः शब्दाः विशेषाः आगताः सन्ति तत्र गति वेगः जवः गति अस्ति स्थित्यन्तरम् यदा स्थिति परिवर्तिता भवति सा तु गति अस्ति यदा तत्र शीघ्रं परिवर्तनं भवति अतिशीघ्रं तदा वेगः यदा तत्र वयम् आकलनं कर्तुं न शक्नुमः एतावति काले एतावत् दूरं गतवन्तः तर्हि एतस्य प्रतिक्षणं कियान् वेगः अस्ति तादृश यदि सामान्य आकलनं न शक्येत तादृश अस्ति जवः तस्मात् मनोजवित्वं भवति इन्द्रियजय कारणतः यथा मनसः जवः अस्ति तादृश जवः भवति विकरण भावः इन्द्रियाणां विना अपि ज्ञान प्राप्ति भवति इति विकरण भावः उक्तम् इन्द्रियाणां यदा ग्रहण करणीयम् अस्ति इन्द्रियाणां विना एव विषयाणां ग्रहणं न शक्यते परन्तु यदा इन्द्रियजय भवति तर्हि विकरण भावः भवति तथा च प्रधान जय भवति प्रकृतौ अस्माकं जय भवति अन्यतपि भवति अन्यता ख्याति मात्रस्य सर्वभावादिष्टित्वं सर्वज्ञातृत्वं भवति यदा सत्त्वस्य पुरुषस्य च अन्यता ख्याति भवति तदा सर्वविध ज्ञानं भवति अनन्तरम् उक्तम् एतत् सर्वं तद्वैराग्यादपि दोषबीजके कैवल्यं यदा एतेषु विषयेषु अपि वैराग्यं भवति नाम सर्वेषु विषयेषु वैराग्यं तदा दोषबीजानां क्षयः भवति तदा कैवल्यं भवति कैवल्यस्थितिः भवति इति उक्तम् तत्र पुनः सावधानं करोति अस्मान् भगवान् सूत्रकारः स्थान्युपनिमन्त्रणे संगस्मयाकरणं पुनरानिप्रसंगात् यदा एतादृशी स्थितिः भवति योगिनः तदा स्थानि जना निमन्त्रणं कुर्वन्ति आह्वयन्ति लोके अपि यदा प्रतिष्ठा भवति तदा स्थानि जना ये तत् स्थाने प्रमुखाः सन्ति ते सम्मानं कुर्वन्ति अथवा एकान्तरे अपि ते योगिनाम् आह्वानं कुर्वन्ति यदा योगी तादृशं भवति तदा तेषु विषयेषु संगस्मयाकरणं तत्र अस्माकम् आसक्तिः न भवेत् संगः न भवेत् तथा च तत्र अहङ्कारः अपि न भवेत् रागः अपि न भवेत् तेषु विषयेषु पुनः पुनः माम् आह्वयेत इति तथा च अहंकार अपि न भवेत् स्मयः अपि न भवेत् समीचीनं मम कृते एतादृशं करोति तदैव आगच्छामि नाम तेन किं पुनरनिष्टं भवितुं शक्नोति पुनः अनिष्टं भवितुं शक्नोति पुनरनिष्टप्रसङ्गात् एतत् न करणीयम् इति उक्ति अनन्तरं विवेकजं ज्ञानं क्षणतत्क्रमयोः संयमात् विवेकजं ज्ञानम् अत्रापि
यथा वस्तूनां परिणमनं भवति तदा अवस्था परिणामाः अस्माभिः अवलोक्य तदा प्रतिक्षणं तत्र परिणमनं भवति परिणामः भवति अस्मिन् क्षणे नूतना घटा उत्पन्ना एक क्षणानन्तरं तत्र पुरातनत्वम् आगच्छति कार्यानं वयं स्वीकृतवन्तः तदा कतिचन दिनानि नूतनं कार्यानं जना वदन्ति कदा क्रीतं नूतनं कार्यानं बहु शुभ शुभ शुभकामना शुभाशय इत्यादिकं सर्वं वदन्ति किञ्चित् द्विमासानन्तरम् अस्तु कदा क्रीतं 2 मासः जाता समीचीनं 5-6 मासः जाता तदा शनैः शनैः पुरातनं कार्यानम् 1 वर्षानन्तरं पुरातनं 5 वर्षानन्तरं अरे बहु पुरातनं कार्यानं जातम् एतत् कदा क्रीतम् इत्यादिकं परन्तु प्रतिक्षणं तत्र पुरातनत्वम् आगच्छति तदा एषः क्षणः अस्ति तेषां क्रमः अस्ति यदा कालः अस्ति कालः नाम समूहरूपेण नास्ति यथा समूहः भवति अन्नस्य समूहः एक अञ्जुलिमितं चणकाः सन्ति तादृशः कालः अस्ति तत्र तु एकस्य क्षणस्य अनन्तरं द्वितीयः क्षणः अस्ति तृतीयः क्षणः चतुर्थः क्षणः अस्ति तेषां क्रमः अस्ति पूर्वक्षणं समाप्तः भवति तदा द्वितीयक्षणस्य क्रमः तृतीयक्षणस्य क्रमः एवं भवति क्षण तत् क्रमयोः संयमात् विवेकजं ज्ञानं तदा विवेकजं ज्ञानं भवति यदा कालस्य विषये वयं क्षणक्रम विषयकं संयमं कुर्मः तदा विवेकजं ज्ञानं भवति इति तथा जाति लक्षण देशैरन्यतानवच्छेदात् तुल्ययोस्तथा प्रतिपत्ति भवति जाति लक्षण देशेन वयं भेदं कुर्मः कथं भेदं कुर्मः जाति कारणतः भेदः भवति यथा पूर्वं वयं दृष्टवन्तः घटः अस्ति पटः अस्ति घटपटः द्वयोः मध्ये भेदः अस्ति जाति कारणतः भेदः अस्ति लक्षण कारणतः भेदः अस्ति एकः वृक्षः लघु अस्ति एकः वृक्षः विशालः अस्ति तर्हि भेदं कर्तुं शक्नुमः वयम् अनन्तरं देशैः एकस्मिन् स्थाने एकः अस्ति द्वितीये स्थाने द्वितीयः अस्ति समानः अस्ति समानौ वृक्षौ स्तः तो परन्तु वयं वदामः तत्र चतुष्पथे वृक्षः अस्ति एषः तु अन्यत्र पर्वते वृक्षः अस्ति तर्हि द्वयोः मध्ये भेदः अस्ति एवं वयं भेदं कर्तुं शक्नुमः जाति कारणतः यदि पृथक् पृथक् जाति अस्ति तदा लक्षण कारणतः यदि जाति समाना अस्ति लक्षणं पृथक् पृथक् दृश्यते तदा वयं भेदं कर्तुं शक्नुमः एकः लघु अस्ति एकः दीर्घः अस्ति तथा च देश कारणतः यदि लघु दीर्घः अपि नास्ति जाति अपि समाना अस्ति परन्तु लक्षणं समाना अस्ति जाति समाना अस्ति तदा देशः पृथक् पृथक् अस्ति एकः एकस्मिन् देशे पूर्वदेशे एकः पश्चिम देशे तदा अस्मिन् स्थाने एषः अस्ति तस्मिन् स्थाने सः अस्ति वयं भेदं कर्तुं शक्नुमः परन्तु यदि एतेषां भेदाः न सन्ति वस्तु तु तुल्यमेव अस्ति समानम् अस्ति ततः क्षणानां कारणतः तस्य प्रतिपत्तिः भवितुं शक्नोति तस्य ज्ञानस्य नाम विवेकजं ज्ञानं विवेकज ज्ञानेन तदा वयं तस्य उपलब्धि कर्तुं शक्नुमः एवं विवेकजं ज्ञानम् अस्ति तदपि तति एतत् विवेकजं ज्ञानम् अस्ति तारकं सर्वविषयं सर्वथा विषयम् अक्रमं चेति विवेकजं ज्ञानं कीदृशं विवेकजं ज्ञानम् अस्ति तारकं तारयति संसारात् पारं नयति सर्वविषयं सर्वेषु विषयेषु अनेन स्पष्टता भवति सर्वथा विषयं सर्वथा अपि एतस्य सर्वप्रकारेण ज्ञानं भवति केवलम् एकदेशीयम् एकप्रकारकं न अक्रमं
सामान्येन वयं क्रमशः ज्ञानं कुर्मः। सामान्य स्थितौ क्रम ज्ञानं भवति, क्रमशः ज्ञानं भवति। एतत् पूर्वं जातम्, एतत् अनन्तरं जातम्, तादृशं क्रमं। परन्तु एष भवति अक्रमं, पूर्वापर क्रमं विना अपि एतेन स्पष्टता भवति। तादृशम् एतत् विवेकजं ज्ञानं कारकं सर्वविषयं सर्वथा विषयम् अक्रमम्। एवं यदा विवेकजं ज्ञानं भवति तदा सत्त्वस्य पुरुषस्य च शुद्धि साम्यं भवति। सत्त्वस्य शुद्धि साम्यं नाम भूत इंद्रिय विषयकम् अस्माकं पंचसु अवस्थासु संयमेन स्पष्टता भवति यत् वस्तुतः एतत् पारमार्थिक रूपेण त्रयाणां गुणानाम् एव परिणामः अस्ति। इंद्रियाणि अपि महाभूतानि अपि। तदा स्पष्टता भवति इंद्रियाणां मूल कारणं महत् अस्ति, महतः तु प्रकृति अस्ति। तदा सत्त्व विषये अस्माकं स्पष्टता भवति। पुरुषः अस्ति, पुरुषस्य अपि शुद्धि साम्यं भवति। एतत् सर्वं यदा द्वयोः समान रूपेण शुद्धि भवति तदा कैवल्य प्राप्ति भवति। एतावत् पर्यन्तं विभूतिपादे उक्तं। विभूतिपादानन्तरं भवति कैवल्यपादः। कैवल्यपादः वदति जन्मौषधि मंत्र तप समाधिगाः सिद्धयः। सिद्धयः पंचविधाः सन्ति। जन्मना भवन्ति, औषधि द्वारेण भवन्ति, मंत्रैः भवति, तपसा भवन्ति, समाधि द्वारेण भवन्ति सिद्धयः। काश्चन जन्मना सिद्धयः भवन्ति, काश्चन औषधि माध्यमेन भवन्ति। रुग्णा जाता अथवा कायकल्प इत्यादिकं कुर्वन्ति तदा औषधि। मंत्रैः सिद्धयः भवन्ति, एकाग्रता भवति मंत्राणां कारणतः, तदा संयमः भवति, एकाग्रता भवति, तेन बह्व्यः सिद्ध्याः प्राप्ताः भवन्ति। बहुवारं वयं पश्यामः किमपि कश्चित् बहु अर्थयुक्तं मन्त्रं न वदति, परन्तु तस्य एकाग्रता तेन मन्त्रेण जाता, तेन सिद्धिः भवति। तपसा सिद्धयः भवन्ति एव, समाधिजाः अपि सिद्धयः उक्ता एव सन्ति। एवं सिद्धयः सन्ति एताः उक्ता। जात्यन्तर परिणामः प्रकृत्या पुरात् दीर्घकरणी आसीत्, स्क्रीन् मध्ये लघु आगता दोषः। जात्यन्तर परिणामः कथं भवति? यदा प्रकृतेः आपूरं भवति। आपूरं कथं भवति? कस्यचित् जन्म पूर्व जन्म नाम इदानीं वर्तमान जन्मनि सहयोगी अभवत्, तस्मिन् महत् सामर्थ्यम् आगतं। पूर्व जन्मनि तादृशं न आसीत्। कथम् एतत् सर्वम् आगतं? तस्य चित्ते संस्काराः तु ते सर्वे आसन्, कारणं तदस्ति। परन्तु तस्मिन् बहिः यत् वयं पश्यामः तत् सर्वं कथं प्रकृतौ एतत् सर्वम् अस्ति, तस्य आपूर्णं जातं तस्मिन्। तथैव औषधि माध्यमेन सिद्धयः भवन्ति। औषधि सेवनं कृतवान्, तर्हि सम्यक् बलम् आगतं, रोगस्य अपसारणम् अभवत्। तत् सर्वमपि प्रकृतौ एतत् सर्वम् अस्ति, तत् आपूर्णं जातं। तथैव मन्त्रेण तपसा समाधया निमित्तम् अप्रयोजकम्। पंचविध निमित्तं यत् उक्तं जन्म औषधि मंत्र तप समाधि, एतत् सर्वं तु अप्रयोजकम् अस्ति प्रकृतीनां। नाम प्रकृति तु एतत् सर्वं प्रकृतिं तत्र न पूरयति, न लेपयति। तदवति वर्णभेदः भवति। एतेषां कारणतः वर्णभेदानाम् आवर्णस्य भेदनं भवति। क्षेत्रिकवत् उदाहरणं दत्तमस्ति। यथा कृषकः अस्ति, सः कृषिक्षेत्रे कुतृणस्य निवारणं करोति, तत्र जलसेचनम् इत्यादिकं करोति, तदा पादपस्य वृद्धिः भवति। तत्र सः किमपि भागता न लेपयति पादपे सस्येषु। सः तु यत् तत्र वारणम् आसीत्, वर्णं यत् करोति, आवरणं करोति, तस्य निवारणं करोति सः। तथैव एतत्
निमित्तं यत् अस्ति पञ्चनिमित्तानि सन्ति एतानि तु तस्य आवरणस्य विच्छेदं कुर्वन्ति तदा प्रकृतितः स्वयमेव तत्र पूर्ति भवति तेन सिद्धयः भवन्ति इति वदति। अग्रे तु एतावदेव। डॉक्टर तुलसी भगिनी एकं प्रश्नं पृच्छति आसीत् तत्र तस्याः कथनम् आसीत् चित्तस्य विषये। तो चित्तस्य विषये अस्ति चित्तं तु सामान्यतः उक्तमस्ति अन्तःकरणम् योगवृत्ति अस्ति विज्ञानभिक्षु यत् वदति तस्य कथनम् अस्ति अन्तःकरणम् इति अस्ति। चित्तम् अन्तःकरण सामान्यम् विज्ञान योग वार्तिके वदति चित्तम् अन्तःकरणं सामान्यं सामान्य अन्तःकरणं मुख मुख दृष्टि भवतु। अन्तःकरण सामान्यं नाम तत्र मनो बुद्धि अहंकारः चित्तम् एतत् सर्वं तु अन्तःकरणम् अस्ति एतत् एव चित्तम् अस्ति। किञ्चित् वयम् अनेन रूपेण अपि वयम् अवगन्तुं शक्नुमः यथा तत्र जिलाधिकारी भवति डिस्ट्रिक्ट मैजिस्ट्रेट भवति सः तु कलेक्टर अपि भवति सः तु दण्डाधिकारी अपि भवति सः तु कार्यस्य निर्वाहकः अपि भवति तस्मिन्नेव सर्वाः शक्तयः निहिताः सन्ति एकस्मिन् एव जने। तथैव अन्तःकरणम् अस्ति तत्रैव सर्वाः शक्तयः निहिताः सन्ति तत्र मनः अपि तत्रैव अस्ति बुद्धिः अपि तत्रैव अस्ति चित्तं तत्रैव अस्ति अहङ्कारः अपि तत्रैव अस्ति। योग दर्शनम तस्य कृते चित्त शब्दं वदति सांख्य दर्शनम बुद्धि शब्दं वदति तो एकम एव एतत् अस्ति चित्तमपि बुद्धि अपि एतत् अस्ति। एतत् त्रिगुणात्मकम् अस्ति त्रयः गुणाः सत्व रजस् तमः। सत्व तु प्रकाशशीला रजः क्रियाशीला तमः स्थितिशीला नियमनशीलः यथा उक्तं तथा स्थितिशीलः अस्ति। तादृश एतेषां गुणानां स्वभावः अस्ति धर्मः अस्ति। एतेषाम् एव प्रथम परिणामः नाम महत् अस्ति। महता एव व्यष्टिरूपेण अस्माकं चित्तम् अस्ति समष्टिरूपेण वैश्विकं नाम समष्टि चित्तम् अस्ति तत्। तो चित्तस्य विषये एषा स्थितिः। श्वः किञ्चित् चित्तस्य विषये इतोपि कतिचन विषयान् वयं चर्चयामः। सर्वेभ्यः नमो नमः।